लंगड़ी ये सब क्यों बनाते रहना है? ऊपर ऊपर इतना पूजा पाठ करवाऊंगा। मेरे दाता ने मुझको बहुत कुछ दिया। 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 मेरा हर सांस तेरा करे शुक्रिया। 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 भर दिया तूने मेरा दामन, भर दिया तूने मेरा दामन। आज मेरे ज़मीं पर नहीं है कदम, आज मेरे ज़मीं पर नहीं है कदम। आ गए मेरा वाले गुरु जी, आ गए मेरा वाले गुरु जी। आज मेरे ज़मीं पर नहीं है कदम, आज मेरे ज़मीं पर नहीं है कदम। जय हो, हरि बोल। हरि बोल, जय हो। जन्मों जन्मों का तेरा मेरा साथ है, जन्मों जन्मों का तेरा मेरा साथ है। जन्मों जन्मों का तेरा मेरा साथ है, जन्मों जन्मों का तेरा मेरा साथ है। मेरे सर पर प्रभु आपका हाथ है, मेरे सर पर प्रभु तेरा हाथ है। मिट गए मेरे सारे भरम, मिट गए मेरे सारे भरम। आज मेरे ज़मीं पर नहीं है कदम, आज मेरे ज़मीं पर नहीं है कदम। आगे आगे मेरा वाले गुरु जी, आगे आगे मेरा वाले गुरु जी। आज मेरे ज़मीं पर नहीं है कदम, आज मेरे ज़मीं पर नहीं है कदम। आज मेरे ज़मीं पर नहीं है कदम, आज मेरे ज़मीं पर नहीं है कदम। बोलिए सच्चे दरबार की जय, सतगुरुदेव भगवान की जय। आज के मुख्य यजमान सुशील जी सहपत्नी पूनम देवी के साथ और देवेंद्र जी मनीषा देवी के साथ कमलेश जी महाराज जी का पूजन करेंगे, शिव महापुराण का पूजन करेंगे, पंच शिव देवता का पूजन करेंगे। गणपति सामने ओम वर्णानां वरसंघानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको। गङ्गणपते नमः। देवी संवृता विद्युत्तामसमप्रभां मृगपति स्कन्दस्थितां भीषणां कन्याभिकर्वालखेटविलस हस्ताभिरासेवितां हस्ते चक्रगदासिखेटविशिखां चापं गुणां तर्जनीं बिभ्राणामललात्मिकां शशिधरां दुर्गां त्रिनेत्रं भजे। भगवत्यै नमः। विष्णु संवृता नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं, नमामि रामं रघुवंशनाथं। विष्णवे नमः। राघवेन्द्र सरकाराय नमः। ध्यानं समारभयामि। सूर्यनारायण ध्यानम्। ॐ एहि सूर्य सहस्राक्षौ तेजो राशि जगपते हनुमन्त्या महाभक्ता सूर्यार्घं दिवाकर। नारायणाय नमः, भास्कराय नमः, आदित्याय नमः, परमसाक्षिणे नमः। ततो शिवध्यानम्। कण्ठे यस्य विराजते हि गरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दी स्कन्दगणाधिराजसहिता श्री विश्वनाथ प्रभो काशी मन्दिर संस्थिताखिल गुरो देवं सदा मङ्गला। शिव महापुराणाय नमः। ध्यानं समर्पयामि। गन्धादि पञ्चोपचार समर्पयामि। नैवेद्यादि दशोपचार समर्पयामि। दक्षिणादि षोडशोपचार समर्पयामि। प्रार्थयेत। वन्दे देव उमापतिं सुरगुरुं, वन्दे जगत्कारणं, वन्दे पन्नगभूषणं मृगधरं, वन्दे पशूनां पतिं, वन्दे सूर्यशशाङ्कवन्दिनयनं, वन्दे मुकुन्दप्रियं, वन्दे भक्तजनं श्रियं च वरदं, वन्दे शिवं शङ्करं, वन्दे शिवं शङ्करं। प्रातः नमस्कारं समर्पयामि। तदा गुरुदेव पूजना। सिद्धो सिबुद्धो सिनिरञ्जनोऽसि, संसार माया परिवर्जनोऽसि, संसार मोहत मोह निद्रा श्री सिद्ध पुरुषाय नमो नमस्ते, श्री सिद्ध पुरुषाय नमो नमस्ते। अखण्डानंद भोगाय शिष्य संतापहारिणे सचिदानंद रूपाय अस्मै श्री गुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः, तस्मै श्री गुरुवे नमः। ॐ बृहस्पते अतिअधर्यो अर्हात्मदेवातिक्रतुमजनेको यदि दयसवसरितपदा तदस्मारणं देहि चित्रं मा उपयामगृहीतोऽसि बृहस्पते त्वै पते योनिर्बृहस्पते त्वा। गुरुदेवाय नमः। गन्धापान्तुः समङ्गलमचास्तुः, अक्षतापान्तुः आयुष्यमस्तुः, दक्षिणापान्तुः बहुदेयं चास्तुः। तदा मण्डले पूजना। ॐ अक्षस्पर्शं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शनेन ददतीं हस्ते प्रसन्नाननं सेवे सर्वमर्दनीमिह महाभग्निं सरोजस्थितां घण्टा शूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताजिर्ददतीं धनातविलस शीतांशुतुल्लाप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतामः पूर्वामत्र सरस्वती मनुमजे सोमवादिजातने या माया मधुकैटभ प्रमथिनी या माहिषोर्भोरणी या त्वं चण्डमण्डमथनी या रक्तवीजासनी शक्ति संबल संबल या सिद्धि परा सा दुर्गा नवकोटि मूर्ति सहिता मां विश्वेश्वरी श्रीकाली बगलामुखी च ललिता धूमावती भैरवी वाताङ्गे भुवनेश्वरी च कमला वज्रगणोदा चामुण्डा गणनाथ रुद्रहिता कुर्वन्तु मंगलम। पहले एक एक करके उनका कर दो। विप्राय नमः, भूदेवाय। सभी को कर दो, दक्षिणा भी देते रहना। लक्ष्मी को बोलो वो लक्ष्मी दे, ताकि हम पे भी लक्ष्मी ज्यादा है। लक्ष्मी के हाथ लक्ष्मी लेना अच्छा है। ओम नमो दिव्ये महादिव्ये शिवाय सततं नमः। नमः प्रवृत्ते भद्रायै एता प्रणता समाता। भवचका किल न सुतिरम्बिके सकल शब्द मही किल ते तनु। निखिल मूर्ति सुमे भवदं भयो मनसि दासि बहि प्रसरासु च। इति विचिन्त शिवे समिता शिवे जगति जातमयत्नवसानिधं स्तुति जपाचन किञ्चन वर्जिता। न खलु काचन कालकलास्ति मे, न खलु काचन कालकलास्ति मे। ॐ मा ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतां मा राष्ट्रे राजन्नः शूर इखव्योतिराधि महारथो जायतां धोत्री निर्मोढा दर्वाणासुः सप्तिः पुरन्द्रियोखा जिष्णुरतिष्ठाः सर्वे यो युवाच यजमान च वीरो जायतां निकां मे नः परजन्यो वर्षतु फलवत्यो न ओषधयः पच्यन्तां योगक्षेमो नः कलवतां मा बिभ्राट् बृहपिबतु संज्ञां मध्वायुधर्जपता भविरुतं मा वातजूतो जो अभिरक्षत्मना प्रजाः उपोपपुरुदा विराजते तं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा गन्धापान्तुः समङ्गलं चास्तुः दक्षिणापान्तुः बहुदेयं।